संस्कृतस्य गंगा प्रवहति देवोऽपि संस्कृतं कथयति। एकत्रिंशः सर्गः श्रीरामादिभिः सह विश्वामित्रस्य मिथिलां प्रति प्रस्थानं मार्गे सायंकाले शोणभद्रतटे विश्रामश्च। अथ तां रजनीं तत्र कृतार्थौ रामलक्ष्मणौ ओषतुर्मुदितौ वीरौ प्रहृष्टेनान्तरात्मना। प्रभातायां तु शर्वर्यां कृतपौर्वाह्निकक्रियौ विश्वामित्रमृषींश्चान्यान् सहितावभिजग्मतुः अभिवाद्य मुनिश्रेष्ठं ज्वलन्तमिव पावकम् ऊचतुः परमोदारं वाक्यं मधुरभाषिणौ। इमौ स्म मुनिशार्दूल किंकरौ समुपागतौ आज्ञापय मुनिश्रेष्ठ शासनं करवावकिम्। एवमुक्ते तयोर्वाक्ये सर्व एव महर्षयः विश्वामित्रं पुरस्कृत्य रामं वचनमब्रुवन्। मैथिलस्य नरश्रेष्ठ जनकस्य भविष्यते यज्ञः परमधर्मेष्ठः तत्र यास्यामहे वयम्। त्वञ्चैव नरशार्दूल सहास्माभिर्गमिष्यसि अद्भुतं च धनुरत्नं तत्र त्वं द्रष्टुमर्हसि। तद्विपूर्वन्नरश्रेष्ठ दत्तं सदसि दैवतैः अप्रमेयबलं घोरं मखे परमभास्वरम्। नास्य देवा न गन्धर्वा नासुरा न च राक्षसाः कर्तुमारोपणं शक्ता न कथञ्चन मानुषाः। धनुषस्तस्य वीर्यं हि जिज्ञासन्तो महीक्षितः न शेकुरारोपयितुं राजपुत्रा महाबलाः। तद्धनुर्नरशार्दूल मैथिलस्य महात्मनः तत्र द्रक्षसि काकुत्स्थ यज्ञं च परमाद्भुतम्। तद्यज्ञफलन्तेन मैथिलेनोत्तमं धनुः याचितन्नरशार्दूल सुनाभं सर्वदैवतैः। आयागभूतन्नृपतेः तस्य वेश्मनि राघव अर्चितं विविधैर्गन्धैर्धूपैश्चागुरुगन्धिभिः। एवमुक्त्वा मुनिवरः प्रस्थानमकरोत्तदा सर्षिसङ्घः सकाकुत्स्थ आमन्त्र्यवनदेवताः। स्वस्ति वोऽस्तु गमिष्यामि सिद्धः सिद्धाश्रमादहम्। उत्तरे जाह्नवीतीरे हिमवन्तं शिलोच्चयम् इत्युक्त्वा मुनिशार्दूलः कौशिकस्सतपोधनः उत्तरां दिशमुद्दिश्य
प्रस्थातुमुपचक्रमे तं व्रजन्तं मुनिवरं अन्वगादनुसारिणां शकटीशतमात्रं तु प्रयाणे ब्रह्मवादिनां मृगपक्षिगणश्चैव सिद्धाश्रमनिवासिनः अनुजग्मुर्महात्मानं विश्वामित्रं तपोधनम् निवर्तयामास ततः सर्षिसङ्घस्य पक्षिणः ते गत्वा दूरमध्वानं लम्बमाने दिवाकरे वासं चक्रुर्मुनिगणाः शोणाकूले समाहिताः ते स्तंगते दिनकरे स्नात्वा हुतहुताशनाः विश्वामित्रं पुरस्कृत्य निषेदुरमितौ जसः रामोऽपि सहसौमित्र मुनिस्तानभिपूज्य च अग्रतो निषसादाथ विश्वामित्रस्य धीमतः अथ रामो महातेजा विश्वामित्रं तपोधनम् पप्रच्छ मुनिशार्दूलं कौतूहलसमन्वितं भगवन् कोन्वयं देशः समृद्धवनशोभितः श्रोतुमिच्छामि भद्रन्ते वक्तुमर्हसि तत्त्वतः नोदितो रामवाक्येन कथयामास सुब्रतः तस्य देशस्य निखिलं ऋषिमध्ये महातपा इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये बालकाण्डे एकत्रिंशत् सर्गः नमः संस्कृताय।